श्रीशिवाभिषेकस्तोत्रम् ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखदनाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिका भर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शंकराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः सांख्याय कर्मणि नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं नो नोबरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामासभवं तदा शस्त्रोपलब्धये ॐ भवाय शर्वाय रुद्राय वरदाय च पशूनाम्पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वश्रिजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः सांख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नो वर प्रभो एवं महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमार गुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतै नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यम् सिध्यतां नोवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीने नपराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे, त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिध्यतां नोवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमार गुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीने पराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुसे। हन्त्रे गोप्तृ त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिध्यतां नोवरप्रभो एवं स्तुत्वा वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिनि ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिध्यतां नौवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुषे हन्त्रे गोप्ते त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिध्यतां नोवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामासभवम् तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिका भर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शंकराय शिवाय च नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणि नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं नो नोवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामासभवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते नित्यं नीलशिखण्डाय शोलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वश्रिजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चवक्त्राय शर्वाय शङ्कराय शिवाय च नमोस्तु नमोऽस्तुवाचस्पतये प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिध्यतां नोवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय पशूना पतए नि उग्रा चपर्दिने महादेवाय भीमाय त्यंबकाय शिवाय च ईशानाय मखदनाय नमस्ते कुमार गुरुवे नीलग्रीवाय मखधानेलग्रीवाय विलोहिताय धूम्राय व्याधीने न पराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः शिवाय च प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यम् नो नोवरप्रभो एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धये ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखध्नाय नमस्ते मखधातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीने नपराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्ते त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चभक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽ स्तुवाच प्रजानां पतये नमः नमो विश्वस्य पतये महतां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामासं तदा शस्त्रोपलब्धये श्रीशिवाभिषेकस्तोत्रं श्रीशिवार्पणमस्तु ॐ श्रीशिवाय नमः